ॐ श्रीमात्रे नमः प्रार्थना ॐ लङ्कायां देवी। कामाक्षी काञ्चिकापुरी प्रद्युम्ने देवी चामुण्डे क्रोञ्चपट्टणे अलम्पुरी जोगुलाम्बा श्रीशैले भ्रमराम्बिका कोल्हापुरी महालक्ष्मी माहुर्येयेकवीरिका उज्जयिन्यां महं काळी पीटिकायां पुरुहूतिका ओड्यायां गिरिजादेवी माणिक्यौ द्राक्षवाटिका हरिक्षेत्रे कामरूपी प्रयागे माधवेश्वरी ज्वालायां वैष्णवीदेवी गया माङ्गल्यगौरिका वाराणां विशालाक्षी काश्मीरे तु सरस्वती अष्टादश सुपीठानि योगिनामतिदुर्लभं सायंकाले पटेन्नित्यं सर्वशत्रुविनाशनं सर्वरोगहरं दिव्यं सर्वसम्पत्करं शुभम्